कृष्ण कृष्ण हरे हरे
जगत रक्षणार्थं राजाधिराज पद गृह्यमानो भक्तवृन्दैक सेवकगणै अर्चक परिवारै नित्य सेव्यमान विश्वविभु विश्वपति ध्रुव पराशराणि भक्तानां अभीष्ट क्रियमाण कनक सुवर्ण मुक्ता भलै मणिभिः आभूषणैः सुशोभितमान द्वारपुर्याः प्राणेश्वर विश्वगुरुस्थान विख्यातमान लक्ष्म्या प्रियपते जगन्नाथस्य द्वारिकाधीश प्रभो प्रतिवर्षानुसारेण अद्य शुभमुहूर्तौ पुरुषुक्तेन पूजनसह गोदुग्ध नवनीत पदार्थै अभिषेक महं करिष्ये। श्री द्वारिकाधीश की जय। पुनर्जगन्नाथ भोजनं कलश पूजनं दीप पूजनं शंख घंटादि पूजन पूर्वक गणपत्यादि देवतानां स्मरणमहं करिष्ये। हस्ते अक्षतां गृहीत्वा ओम तत्वाजामि ब्रह्मणा वन्दनान् सदा शास्त्रे यजमानो अभिवेः अहेरमानो वरुणे अगोचुर्सको समान आयु प्रमोघे। अस्मिन् कलशे वरुणं संगं सपरिवारं सशक्तिकम् आवाहयामि। गन्धेन प्रपूजये। पूर्वे ऋग्वेदाय नमः। ऋग्वेदं पूजयामि। यजुर्वेदाय नमः। यजुर्वेदं पूजयामि। पश्चिमे सामवेदाय नमः। सामवेदं पूजयामि। उत्तरे अथर्ववेदाय नमः। अथर्ववेदं पूजयामि। जलमध्ये पदे वरुणाय नमः। गन्धाक्षतपुष्पाणि समर्पयामि। कलशम् अभिमन्त्रये। ॐ जय जयधानि प्रचरन्ति शिखा हस्तानि गम्भीराः एकादशहस्रयो यदेव धन्वा निधन्वसे। ऋषिबीजेन श्रीवरदां तीर्थान्यवैर ओमिति धिनवामनसि कृत्य भूमिते कवचेनावरुन्ध्य मत्समुद्रमाचार्य ॐ वरुणाय नमः इत्यनेन अष्टवारम् अभिमन्त्य ततः प्रार्थये। नमो नमस्ते स्फटिकप्रभाय सुश्वेताहाराय समान्यताय सुभाषस्ताय शशासनाय जयाधिनाथाय नमो नमस्ते। वासवाय नमस्तुभ्यं भगवती जीवनाय यावत् पूजां करिष्यामि तावत् त्वं संशिरो भव। वरुणाय नमः प्रार्थनापूर्वक नमस्कारान् समर्पयामि। तस्मात् उदकं गृहीत्वा स्व आत्मानं स्वशरीरस्य पूजा सम्मानं सम्प्रोक्षये। अपवित्र पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरे पुण्डरीकाक्षं सवार्याभ्यन्तरस्वते। एवं सर्वान् पवित्रीकृत्य हस्ते गन्धाक्षरपुष्पं गृहीत्वा ॐ चन्द्रमा मनसो जातचक्षो सोऽजो अजायत श्रोत्राद्वायस्य प्राकर्षमुखा दग्निरजायतो। दीपं प्रयच्छामि देवाय परमात्मने। त्राहि मां निर्दया घोरा दीपज्योति नमोस्तुते। कर्मसाक्षिणे स्थापितदीपस्तु देवेभ्यो नमः सकलपूजार्थे। गन्धाक्षरपुष्पाणि समर्पयामि। दीपमुद्रां प्रदर्श्य हस्ते पुष्पं गृहीत्वा शङ्खं ध्याये। ॐ पंचजन्यः पुरोहितः वरीमहे महागयं उपयामगृहीतो सग्ने त्वं वर्चसे एव केष्यो निर्विघ्ने त्वां त्वगः। आयर्याय विद्महे आवाहनाय धीमहि तन्नो शङ्खः प्रचोदयात्। संसस्तदेभ्यो नमः सकलपूजार्थे गन्धाक्षरपुष्पाणि समर्पयामि। शङ्खमुद्रां प्रदर्श्य हस्ते पुष्पं गृहीत्वा गन्धां पूजये। ॐ सुपर्णो श्रीकरुणा श्रीहृदे शिरो गायत्रं चक्षुर्सहस्रकं तारे पक्षौ महात्मा सन्ताभ्यो सङ्ग्रामी ययुगो विराम सावदे सर्वमावदे जगनीयं पर्यं विद्याः सभा सुवर्णो
पुष्पं गृहीत्वा ॐ नमः शम्भवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओंकारं बिंदु संयुक्तं नित्यं ध्यायन्ति योगिना कामदं मोक्षदं देवम् ओंकाराय नमो नमः शंभ सदाशिवाय नमः ध्यायामि समर्पयामि हस्ते पुष्पं गृहीत्वा ॐ श्रेयसपदे अग्निरदर्शो आदेयः व्योमद्विपातिकृतो मज्जनेको यदीदयच्छवसरे तत्रया ततरधमासु द्रविणं देहि चितरं मा अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः वसुदेवसुतं देवं वसुधानुरवर्धनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं परमात्मने नमः जगद्गुरुवे नमः ध्यायामि समर्पयामि आदित्यस्य नमस्कारं यः कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते भुवनभास्कराय नमः सकलपूजार्थे गन्धाक्षरपुष्पाणि समर्पयामि इन्द्रादिदशदिक्पालेभ्यो नमः सकलपूजार्थे गन्धाक्षरपुष्पाणि समर्पयामि हस्ते तुलसीपत्रसपुष्पं गृहीत्वा वारिकाधीशं ध्याये ॐ विष्णो राधारमसे विष्णो सप्तेषु विष्णो षोडशे विष्णो गुरोरे वैष्णवमसे विष्णवे स्वाहा चतुर्भुजं अहं वन्दे शङ्खचक्रगदाधरं
च मे सुद्रुताश्च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे शक्तिश्च मे सपीतिश्च मे क्रकिश्च मे वृष्टिश्च मे जैत्यञ्च म औद्भिद्यञ्च जग्नेन कल्पन्ताम् ॐ पयः पृथिव्यां पय ओखधि उपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशा सन्तु मह्यम् भगवते द्वारिकानाथाय नमः। पंचामृत स्नानम समर्पयामी। जन्माष्टमीना पावन पर्वे द्वारिका नगरीना दर्शन करिए અને અત્યારે દ્વારિકાધીશને પ્રણામ કરીએ। વર્ષમાં એકવાર થતું ખુલ્લા પડદે સ્નાન કે જે આપણે નિહાળી રહ્યા છીએ અને ભગવાનનું નિર્માણ કરે હરે કૃષ્ણ મેલો వనిత ముఖ మజ్జనము వడిదెచ్చెను కనుదెరవు నా తండ్రి కమలాప్తుడు దయించే వనిత ముఖ మజ్జనము వడిదెచ్చెను మనసి మీ తండ్రిదే ముద్దాడ జరగి ధనుజాంత కుండైక తగమే మనసి మీ తండ్రిదే ముద్దాడ జరగి ధనుజాంత కుండైక తగమే మధుచ సర్గరాయుతం పంచామృతం మయానీతం స్నానార్థం ప్రతిగృహ్యతాం భగవతే ద్వారికానాథాయ నమః పయస్నానం సమర్పయామి। ત્યારબાદ શુદ્ધોદક સ્નાન ત્યારબાદ હરે કૃષ્ણ ત્વમેકં શરણ્યં ત્વમેકં વરેણ્યં ત્વમેકં જગત્પાલકં સ્વપ્રકાશમ ત્વમેકં જગત્કર્તૃપાર્તૃ પ્રહર્તુમ ત્વમેકં પરમ નિશ્ચલમ નિર્વિકલ્પમ। ભગવાન શ્રી કૃષ્ણના દર્શન કરતી વખતે મંગળા આરતીથી ખુલ્લા પડદે સ્નાન સુધી આપણે પહોંચ્યા। જન્માષ્ટમીના પવિત્ર દિવસે જન્મોત્સવમાં આપ અમારી સાથે હશો મોડી રાત સુધી। ત્યાં સુધી આપણે ભગવાન શ્રી કૃષ્ણનું કીર્તન કરતા રહીશું। శ్రీ వెంకటాద్రిపతి శ్రీరమణుడా దేవతలు మునులు చెందిన నారదాదులు అవలను పాడేరు ఆకాశమునందు దేవతలు మునులు చెందిన నారదాదులు అవలను పాడేరు ఆకాశమునందు హరి కృష్ణ మేలుకోను ఆది పురుష తర్వాత నామోము తప్పకిటు చూడు హరి కృష్ణ మేలుకో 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 పరమ పురుషుడు గోపాల బాలుడైనాడు పరమ
పురుషుడు గోపాల బాలుడైనాడు మురహరుడు ఎదుట ముద్దుగారేనిదివో పరమ పురుషుడు గోపాల బాలుడైనాడు మురహరుడు ఎదుట ముద్దుగారేనిదివో పరమ పురుషుడు వేద పురాణములలో విహరించే దేవుడు ఆది మూలమైనట్టి అల బ్రహ్మము వేద పురాణములలో విహరించే దేవుడు ఆది మూలమైనట్టి అల బ్రహ్మము శ్రీదేవి పాలిట చలగే నిధానము సేదదేరి యశోదకు శిశువాయనిదివో శ్రీదేవి పాలిట చలగే నిధానము సేదదేరి యశోదకు శిశువాయనిదివో పరమ పురుషుడు